शत्रुसंहारक एकदन्तस्तोत्रं देवर्षयवूचुः नमस्ते कजवक्त्राय गणेशाय नमो नमः अनन्तानन्दभोक्त्रे वै ब्रह्मणे ब्रह्मरूपिणे आदिमद्यान्तहीनायाचराचरमयाय ते अनन्तोदरसंस्थाया नाभिशेषाय ते नमः कर्त्रे पात्रे च संहर्त्रे त्रिगुणानामधीस्वरा सर्वसत्ताधरायैव निर्गुणाय नमो नमः सिद्धिबुद्धिपते तुभ्यं सिद्धिबुद्धिप्रदाय च ब्रह्मभूताय देवे सगुणाय नमो नमः परसुं दधते तुभ्यं कमलेन प्रसोभिने पासाभयदरायै वा महोदर नमो नमः मूषकारूढदेवाय मूषकद्भजिने नमः आदिपूज्याय सर्वाय सर्वपूज्याय ते नमः गुणसंयुक्तकायाय निर्गुणात्मकमस्तका तयोरभेदरूपेणा चैकदन्ताय ते नमः वेदान्तगोचरायै वा वेदान्तालभ्यकायते योगाधीशाय वै तुभ्यं ब्रह्माधीशाय ते नमः अपारगुणधाराय अनन्तमाय प्रचालका नानावतारभेदाय सन्तिदाय नमो नमः वयं धन्या वयं धन्या ऐदृष्टो गणनायकः ब्रह्म भूयमयः साक्षात् प्रत्यक्षं पुरुतः स्थितः एवं स्तुत्वा प्रहर्षेणानऋतुर्भक्तिसंयुताः सास्रुनेत्रान् सरोमां चां दृष्ट्वा ताण्डुण्ढुरब्रवीत् एकदन्त उवाचा वरं वृणुत देवे सा दास्यामि तं न सन्देहो भवेद्यद्यपि दुर्लभः भवत्कृतं मदीयं यः स्तोत्रं सर्वार्दं भवेत् पठते शृण्वते देवानानासीतिप्रदं द्विजाः शत्रुनाशकरं चैवं ते पुत्रपौत्रादिकं सर्वं लभते पाठतो नरः इति श्रीमन्मुद्गलपुराणे द्वितीये खण्डे एकदन्तचरिते द्विपञ्चाशत्तमोऽध्याये एकदन्तस्तोत्रं सम्पूर्णम्